शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। नारायणसमारम्भां व्यासशङ्करमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। तेजोमण्डलमध्यगं त्रिनयनं दिव्याम्बरालङ्कृतं देवं पुष्पसरेक्षुकार्मुकलसन्माणिक्यपात्राभयम् बिभ्राणं करपङ्कजे मदगजस्कन्धाधिरूढं विभुं शास्तारं शरणं भजामि सततं त्रैलोक्यसम्मोहनम्। महाशास्ता शिरः पातु फालं हरिहरात्मजः कामरूपीदृशौ पातु सर्वज्ञो मे श्रुति सदा घ्राणं पातु कृपाध्यक्षो मुखं गौरीप्रियः सदा वेदाध्यायी च मे जिह्वां पातु मे चुबुकं गुरुः कण्ठं पातु विशुद्धात्मा स्कन्धौ पातु सुरार्चितः बाहून् पातु विरूपाक्षः करौ तु कमलाप्रियः भूताधिपो मे हृदयं मध्यं पातु महाबलः नाभिं पातु महावीरः कमलाक्षोऽवतात्कटिम् अपानं पातु विश्वात्मा गुह्यं गुह्यार्धवित्तमः ऊरुं पातु गजारूढो वज्रधारी च जानुनी जङ्घे पात्वङ्कुशधरः पादौ पातु महामतिः सर्वाङ्गं पातु मे नित्यं महामाया विशारदः पुण्यपम्पानदीतीरे शबरीपर्वते स्थिते देवालये प्रभुं ध्यायेत् मणिकण्ठं सुरेश्वरम्